भूसूक्तम्। ॐ भूमिर्भूम्नाद्यौर्वरिणान्तरिक्षम् महित्वा उपस्थे ते देव्यदितेऽग्निमन्नादमन्नाद्यायादधे। आयङ्गौः पृश्निरक्रमीदसनन्मातरम् पुनः पितरम् च प्रयन् सुवः। त्रिगुंशद्धाम विराजति वाक्पतङ्गायसि श्रिये प्रत्यस्य वहद्युभिः। अस्य प्राणादपानत्यन्तश्चरति रोचना व्यख्यन्महिषः सुवः। यत्त्वा क्रुद्धः परोपमन्युना यदवर्त्या सुकल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि। यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवावसवश्च समाभरन्। मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी वासुकी ब्रह्मवर्चसः पितॄणाम् श्रोत्रम् चक्षुर्मनः। देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सीदा। समुद्रवती सावित्री अनो देवी मह्यङ्गी महोधरणी महो अत्यतिष्ठत्। शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सरसिज इह। वायुमती जलशयनी स्वयं धाराजा सत्यन्तोपरिमेदिनी सोपरिधत्तङ्गाय। विष्णुपत्नीम् महीम् देवीम् माधवीम् माधवप्रियाम् लक्ष्मीप्रियसखीम् देवीम् नमाम्यच्युतवल्लभाम्। धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात्। शृण्वन्ति श्रोणाममृतस्य गोपाम् पुण्यामस्या उपशृणोमि वाचम्। महीम् देवीम् विष्णुपत्नीमजूर्याम् प्रतीचीमेनागुम् हविषा यजामः। त्रेधा विष्णुरुगायो विचक्रमे महीम् दिवम् पृथिवीमन्तरिक्षम् तच्छ्रोणैति श्रव इच्छमाना। पुण्यग्श्लोकम् यजमानाय गृह्णति स्योना पृथिवी भवानृक्षरा निवेशनी यच्छा नः शर्म सप्रथाः। अदितिर्देवा गन्धर्वा मनुष्याः पितरोऽसुरास्तेषागुं सर्वभूतानाम् माता मेदिनी महता मही सावित्री गायत्री जगत्युर्वी पृथ्वी बहुला विश्वा भूता कतमा काया सा सत्ये चमृतेति वसिष्ठः। इक्षुशालियवनस्य पलाढ्ये पारिजाततरुशोभितमूले स्वर्णरत्नमणिमण्डपमध्ये चिन्तयेत् सकललोकधरित्रीम्। श्यामाम् विचित्राम् नवरत्नभूषिताम् चतुर्भुजाम् तुङ्गपयोधरान्विताम् इन्देवराक्षीम् नवशालिमञ्जरीम् शुकम् दधानाम् शरणम् भजामहे। सक्तुमिवतित उना पुनन्तो यत्र धीरा मनसा वाचमक्रत। अत्रा सखायः सख्यानि जानते भद्रैषाम् लक्ष्मीर्निहिताधिवाची। ॐ शान्तिः शान्तिः शान्तिः।